ब्रह्मणस्पत नः शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रियवतु आनो दिवो बृहदः पर्वतादा सरस्वती यजदागन्तु यज्ञम् हवन् देवी जुजुषाणा कृताचीशग्मान्नो वाचमुषति शृणोतु बृहस्पते अधियधर्यो अर्हाद्युमद्विभातिक्रतुमज्जनेषु यद्दीदयच्छवसर्त प्रजा ततस्मासु द्रविणन्धेहि चित्रम् श्रीमहागणाधिपतये नमः श्रीमहासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ॐ भक्षा एहि इहिमा मा आविशा विषदीर्घायुत्वाय दीर्घायुत्वाय शन्तनुत्वाय दीर्घायुत्वायेति दीर्घायुत्वाय शन्तनुत्वाय रायः शन्तनुत्वायेति शन्तनोत्वाय रायस्पोषाय पोषाय वर्चसे वर्चसे सुप्रजास्त्वाय सुप्रजास्त्वाय सुप्रजास्त्वायेति सुप्रजाः त्वाय एहि इहि वसो वसो पुरो वसो वसो इति वसो पुरो वसो प्रियः पुरो वसो इति पुरः वसो प्रियो मे हृदः हृदोऽसि अस्य अश्विनोः अश्विनोस्त्वा त्वा बाहुभ्याम् बाहुभ्यागुं सख्यासम् बाहुभ्यामिति बाहुभ्याम् सख्यासम् नृचक्षसम् नृचक्षसम् त्वा नृचक्षसमिति नृचक्षसम् त्वा देवा देव सोमा सोमसुचक्षाः सुचक्षाव सुचक्षा इति सुचक्षाः अवख्येषम् खेषम् मन्द्रा मन्द्राभिभूतिः अभिभूतिः केतुः अभिभूतिरित्यभिभूतिः केतुर्यज्ञानाम् यज्ञानाम् वाग्जुषाणा जुषाणा सोमस्य सोमस्य तृप्यतु मन्द्रा मन्द्रा स्वर्वाची स्वर्वाच्यदितिः स्वर्वाचीति सो अर्वाची अदितिरनाहतशीर्ष्णी अनाहतशीर्ष्णी वाक् अनाहतशीर्ष्णीत्यनाहतशीर्ष्णी वाग्जुषाणा जुषाणा सोमस्य सोमस्य तृप्यतु वा एहि इहि विश्वचर्षणे शम्भोः विश्वचर्षण इति विश्वचर्षणे शम्भोर्मयो भूः शम्भोरिति शम्भोः मयो भूः स्वस्ति मयो भूरिति मयः भूः स्वस्ति मा हरिवर्णा हरिवर्णप्रा हरिवर्णेति हरिवर्णा प्रचला चरक्रत्वे
क्रत्वे दक्षाय दक्षाय रायः रायस्पोषाय पोषाय सुवीरतायै सुवीरतायै सुवीरताय इति सुवीरतायै मा राजन् राजन्वी विबीभिषः बीभिषो मा हार्दित्रिषा त्रिषावधीः वधीरिति वधीः प्रषणे शुष्मायायुषे आयुषे वर्चसे वर्चस इति वर्चसे वसुमद्गणस्य सोमा वसुमद्गणस्येति वसुमद्गणस्य सोमदेवा देवते ते मतिविदः मतिविदः प्रातः सवनस्य मतिविद इति मतिविदः प्रातः सवनस्य गायत्र छन्दसः प्रातः सवनस्येति प्रातः सवनस्य गायत्र छन्दस इन्द्रपीतस्य गायत्र छन्दस इति गायत्रा छन्दसः इन्द्रपीतस्य नराशकुंसपीतस्य इन्द्रपीतस्येतीन्द्रपीतस्य नराशकुंसपीतस्य पितृपीतस्य नराशकुंसपीतस्येति नराशकुंसपीतस्य पितृपीतस्य मधुमतः पितृपीतस्येति पितृपीतस्य मधुमत उपहूतस्य मधुमत इति मधुमतः उपहूतस्योपहूतः उपहूतस्येत्युपहूतस्य उपहूतो भक्षयामि उपहूत इत्युपहूतः भक्षयामि रुद्रवद्गणस्य रुद्रवद्गणस्य सोमा रुद्रवद्गणस्येति रुद्रवद्गणस्य सोमदेवा देवते ते मतिविदः मतिविदो माध्यन्दिनस्य मतिविद इति मतिविदः माध्यन्दिनस्य सवनस्य सवनस्य त्रिष्टुप्छन्दसः त्रिष्टुप्छन्दस इन्द्रपीतस्य त्रिष्टुप्छन्दस इति त्रिष्टुप्छन्दसः इन्द्रपीतस्य नराशकुंसपीतस्य इन्द्रपीतस्येतीन्द्रपीतस्य नराशकुंसपीतस्य पितृपीतस्य नराशकुंसपीतस्येति नराशकुंसपीतस्य पितृपीतस्य मधुमतः पितृपीतस्येति पितृपीतस्य मधुमत उपहूतस्य मधुमत इति मधुमतः उपहूतस्योपहूतः उपहूतस्येत्युपहूतस्य उपहूतो भक्षयामि उपहूत इत्युपहूतः भक्षयाम्यादित्यवद्गणस्य आदित्यवद्गणस्य सोमा आदित्यवद्गणस्येत्यादित्यवद्गणस्य सोमदेवा देवते ते मतिविदः मतिविदस्तृतीयस्य मतिविद इति मतिविदः तृतीयस्य सवनस्य सवनस्य जगती छन्दसः जगती छन्दस इन्द्रपीतस्य जगती छन्दस इति जगती छन्दसः इन्द्रपीतस्य नराशकुंसपीतस्य इन्द्रपीतस्येतीन्द्रपीतस्य नराशकुंसपीतस्य पितृपीतस्य नराशकुंसपीतस्येति नराशकुंसपीतस्य पितृपीतस्य मधुमतः पितृपीतस्येति पितृपीतस्य मधुमत उपहूतस्य मधुमत इति मधुमतः उपहूतस्योपहूतः उपहूतस्येत्युपहूतस्य
उपहूतो भक्षयामि उपहूत इत्युपहूतः भक्षयामीति भक्षयामि आप्यायस्व प्यायस्व समेतो हेतु ते विश्वदः विश्वदः सोम वृष्णियमिति वृष्णियम् वाजस्य सङ्गथ इति सङ्गथे हिन्वमे मे गात्रा हरिवः हरिवो गणान् हरिवरिति हरिवः गणान्मे विकीदृशः तीदृश इति तीदृशः शिवो मे सप्तर्षीनिति सप्तर्षीन् उपतिष्ठस्व तिष्ठस्व मा मे वा नाभिमति अधिगाः गा इति गाः सोममृताः अमृता अभूमादस्मज्योतिः ज्योतिरविधाम देवानिति देवान् किमस्मान् कृणवदरातिः किमु उधूर्तिः मर्त्यस्येति यन्मे महात्मनः आत्मनो अभूदग्निः तत्पुनः जातवेदा विचर्षणिः जातवेदा इति जाता वेदाः विचर्षणिरिति विचर्षणिः पुनरग्निः अग्निश्चक्षुः चक्षुरदात् पुनरिन्द्रः इन्द्रो बृहस्पतिरिति बृहस्पतिः पुनर्मे अश्विना युवम् चक्षुरा धत्तमक्ष्योः अक्ष्योरित्यक्ष्योः इष्टयजुषस्ते इष्टयजुष इतीष्टयजुषः ते सोमस्तुतस्तोमस्य शस्तोक्थस्य स्तुतस्तोमस्येति स्तुता स्तोमस्य शस्तोक्थस्य हरिवतः शस्तोक्थस्येति शस्ता उक्थस्य हरिवत इन्द्रवीतस्य हरिवत इति हरिवतः इन्द्रवीतस्य मधुमतः इन्द्रवीतस्येतीन्द्रवीतस्य मधुमत उपहूतस्य मधुमत इति मधुमतः उपहूतस्योपहूतः उपहूतस्येत्युपहूतस्य उपहूतो भक्षयामि उपहूत इत्युपहूतः भक्षयामीति भक्षयामि आपूर्यास्था आपूर्या इत्यापूर्याः स्था पूरयत प्रजया च प्रजयेति प्रजया च धनेन च चेति च एतत्ते ते
तथा ये च त्वामनु अन्वेतत् एतत्ते ते पितामह प्रपितामह ये प्रपितामहेति प्रपितामह ये च त्वामनु अन्वत्र अत्र पितरो यथा भागम् मन्दध्वम् यथा भागमिति यथा भागम् मन्दध्वम् नमो वः पितरो रसाय नमः नमो वः पितरः शुष्माय नमः नमो वः पितरो जीवाय नमः नमो वः पितरः स्वधायै नमः स्वधायामिति स्वधायै नमो वः पितरो मन्यवे नमः नमो वः पितरो घोराय पितरो नमः नमो वः घोये एतस्मिन् लोके युष्मानुस्ते तेनो अनुये अस्मिन् लोके मां तेनो अनुये एतस्मिन् लोके यूयं तेषां वसिष्ठा भूयास्तये अस्मिन् लोकेऽहं तेषां वसिष्ठो भूयासं प्रजापत इति प्रजापते न त्वदेतान्यन्यः अन्यो विश्वा जातानि परिता ता बभूवेति बभूव यत्कामा इति यत् कामः ते जुहुमस्तद् तन्नः नो अस्तु वयग्रस्याम पतयो रयीणामिति रयीणाम् देवकृतस्यैन सह देवकृतस्येति देवाकृतस्य येन सोऽभयजनम् अभयजनमसि अभयजनमित्यभयजनम् असि मनुष्यकृतस्यैन सह मनुष्यकृतस्येति मनुष्यकृतस्य येन सोऽभयजनम् अभयजनमसि अभयजनमित्यभयजनम् असि पितृकृतस्यैन सह पितृकृतस्येति पितृकृतस्य येन सोऽभयजनम् अभयजनमसि अभयजनमित्यभयजनम् अप्सु भूतस्य अप्सित्यपूर्सु
धौतस्य सोमा सोमदेवा देवते ते नृभिः नृभिः सुतस्य नृभिरिति नृभिः सुतस्येष्टयजुषः इष्टयजुषस्तुतस्तोमस्य इष्टयजुष इतीष्टायजुषः स्तुतस्तोमस्य शस्तोक्थस्य स्तुतस्तोमस्येति स्तुता स्तोमस्य शस्तोक्थस्य यः शस्तोक्थस्येति शस्ता उक्थस्य यो भक्षः भक्षो अश्वसनिः अश्वसनिर्यः अश्वसनिरित्यश्वसनिः यो गोसनिः गोसनिस्तस्य गोसनिरिति गोसनिः तस्य ते पितृभिः पितृभिर्भक्षं कृतस्य पितृभिरिति पितृभिः भक्षं कृतस्योपहूतस्य भक्षं कृतस्येति भक्षं कृतस्य उपहूतस्योपहूतः उपहूतस्येत्युपहूतस्य उपहूतो भक्षयामि उपहूत इत्युपहूतः भक्षयामीति भक्षयामि महीनां पयः पयोऽसि असि विश्वेषां देवानां तनोरध्यासम् रध्यासमद्या अद्य पृषदीनां ग्रहं पृषदीनां ग्रहः ग्रहोऽसि असि विष्णोर्हृदयमसि अस्येकम् एकमिष विष्णुः त्वानो विचक्रमे भूतिः भूतिर्दध्ना घृतेन वर्धतां तस्य मेष्टस्य इष्टस्य वीतस्य द्रविणमा गम्यात् ज्योतिरसि असि वैश्वानरम् पृश्नियै दुग्धं यावतीत्यावा पृथिवी यावा पृथिवी महित्वा द्यावा पृथिवी इति द्यावा पृथिवी महित्वा यावत् महित्वेति महित्वा यावच्च सप्त सिन्धवः सिन्धवो वितस्थुरिति वितस्थुः तावन्तमिन्द्र इन्द्रते ते ग्रहं सहोर्जा गृह्णाम्यस्तृतम् अस्तृतमित्यस्तृतम् यत्कृष्णशकुनः पृषदाज्यम् कृष्णशकुन इति कृष्णशकुनः पृषदाज्यमिति पृषद आज्यम् अवमृषेत् शूद्राः अवमृषेदित्यवमृषेत् शूद्रा अस्य प्रमायुगाः स्युः प्रमायुगा
इति प्रामायुगाः स्युर्यत् यच्छ्वा स्वावमृषेत् अवमृषेत् चतुष्पादः अवमृषेदित्यवमृषेत् चतुष्पादोऽस्य चतुष्पाद इति चतुः पादः अस्य पशवः पशवः प्रमायुगाः प्रमायुगाः स्युः प्रमायुगा इति प्रामायुगाः स्युर्यत् यत्स्कन्देत् स्कन्धेर्यजमानः यजमानः प्रमायुगः प्रमायुगः स्यात् प्रमायुग इति प्रामायुगः स्यात् पशवः पशवो वै वृषधाज्यम् वृषधाज्यम् पशवः वृषधाज्यमिति पृषद् आज्यम् पशवो वै वा एतस्य स्कन्दन्ति स्कन्दन्ति यस्य पृषधाज्यम् पृषधाज्यग्स्कन्दति पृषधाज्यमिति पृषद् आज्यम् स्कन्दति यत्पृषधाज्यम् पृषधाज्यम् पुनः पृषधाज्यमिति पृषद् आज्यम् पुनर्गृह्णाति गृह्णाति पशूनेवास्मै पुनर्गृह्णाति गृह्णाति प्राणः प्राणो वै प्राण इति प्राणः वै पृषधाज्यम् पृषधाज्यम् प्राणः पृषधाज्यमिति पृषद् आज्यम् प्राणो वै प्राण इति प्राणः वा एतस्य स्कन्दति यस्य पृषधाज्यम् पृषधाज्यग्स्कन्दति पृषधाज्यमिति पृषद् आज्यम् स्कन्दति यत्पृषधाज्यम् पृषधाज्यम् पुनः पृषधाज्यमिति पृषद् आज्यम् पुनर्गृह्णाति गृह्णाति प्राणमिति प्राणम् अस्मै पुनः पुनर्गृह्णाति गृह्णाति हिरण्यमवधाय गृह्णाति अवधायेत्यवधाय गृह्णात्यमृतम् अमृतम् वै हिरण्यम् प्राणः प्राणः पृषधाज्यम् प्राण इति प्राणः पृषधाज्यममृतम् पृषधाज्यमिति पृषद् आज्यम् अस्य प्राणे दधाति प्राण इति प्राणे दधाति शतमानम् भवति शतमानमिति शतमानम् भवति शतायुः पुरुषः शतायुरिति शतायुः पुरुषः शतेन्द्रियायुषी शतेन्द्रिय इति शता इन्द्रियः आयुष्येव एवेन्द्रिये इन्द्रिये प्रतिष्ठति तिष्ठत्यश्वम् अवघ्रापयति प्राजापत्यो वै प्राजापत्य इति प्राजापत्यः
वा अश्वः अश्वः प्राजापत्यः प्राजापत्यः प्राणः प्राजापत्य इति प्राजापत्यः प्राणस्वाद् प्राण इति प्राणः स्वादेव एवास्मै अस्मै योनेः प्राणम् प्राणन्निः प्राणमिति प्राणम् निर्मिमीते मिमीते विभै वा एतस्य यज्ञः यज्ञश्चिद्यते छिद्यते यस्य पृषदाज्यम् स्कन्दति पृषदाज्यमिति पृषद आज्यम् स्कन्दति वैष्णव्यर्च पुनर्गृह्णाति यज्ञः यज्ञो वै विष्णुर्यज्ञेन यज्ञेनैव एव यज्ञम् यज्ञपुंसम् सन्तनोति तनोति देवसवितः सवितरेतत् एतत्ते ते प्राह आहतत् तत्प्रच सुवप्रच यज बृहस्पतिः ब्रह्मायुष्मत्याः आयुष्मत्या ऋचः ऋचो मा गातनोपात् साम्नः तनोपादिति तनोपात् साम्नः सत्याः सत्यावः व आशिषः सन्तु आशिष इत्याशिषः सन्तु सत्याकूतयः आकूतयभृतम् आकूतय इत्याकूतयः अभृतम् च सत्यम् च वदतस्तुतदेवस्य सवितुः प्रसवे स्तुतस्य प्रसव इति प्रसवे स्तुतस्य स्तुतमसि अस्योर्जम् मह्यग्रस्तुतम् दुहामा स्तुतस्य स्तुतम् गम्यात् शस्त्रस्य शस्त्रमसि अस्योर्जम् मह्यगम् शस्त्रम् दुहामा शस्त्रस्य शस्त्रम् गम्यादिन्द्रियावन्तः इन्द्रियावन्तो मनामहे इन्द्रियावन्त इतीन्द्रियावन्तः वनामहे धुक्षीमहि प्रजामिति प्रजाम् ईशमिजीशम् सा मे सत्याशीः आशीर्देवेषु आशीरित्याशीः देवेषु भूयात् ब्रह्मवर्चसमिति ब्रह्मवर्चसम्
मा आगम्यात् गम्यादिति गम्यात् यज्ञो बभूव बभूवसः स आबभूव बभूवसः स प्रजज्ञे यज्ञे सः स वावृधे वावृध इति वावृधे स देवानामधिपतिः अधिपतिर्बभूव अधिपतिरित्यधिपतिः बभूवसः सो अस्माकम् अधिपतीन् करोतु अधिपतीनित्यधिपतीन् करोतु भयग्रस्याम श्यामपतयः पतयोर्हीणामिति रहीणाम् यज्ञो वै यज्ञपतिम् दुहे यज्ञपतिमिति यज्ञपतिम् दुहे यज्ञपतिः यज्ञपतिर्वा यज्ञपतिरिति यज्ञपतिः यज्ञम् दुहे सः स यः स्तुतशस्त्रयोर्दोहम् स्तुतशस्त्रयोरिति स्तुतशस्त्रयोर्दोहमविद्वान् यजते तम् यज्ञः यज्ञो दुहे सः स इष्ट्वा पापीयान् भवति यः य एनयोर्दोहम् विद्वान् यजते सः स यज्ञम् दुहे सः स इष्ट्वा वसीयान् भवति स्तुतस्य स्तुतमसि अस्योर्जम् मह्यग्रस्तुतम् दुहामा स्तुतस्य स्तुतम् गम्यात् शस्त्रस्य शस्त्रमसि अस्योर्जम् मह्यगो शस्त्रम् दुहामा मा शस्त्रस्य शस्त्रम् गम्यादिति आहैषः एष वै स्तुतशस्त्रयोर्दोहः स्तुतशस्त्रयोरिति स्तुतशस्त्रयोः दोहस्तम् तय्यः एवम् विद्वान् यजते दुह एव यज्ञमिष्ट्वा वसीयान् भवति येनाय पत्वने स्वाहा वट् स्वयमभिगोर्ताय नमः स्वयमभिगोर्तायेति स्वयम् अभिगोर्ताय नमो विष्टम्भाय धर्मणे
विष्टम्भायेति वीस्तम्भाय कर्मणे स्वाहा स्वाहा वट वट स्वयमभिगोर्ताय नमः स्वयमभिगोर्तायेति स्वयम् अभिगोर्ताय नमः परिधये परिधये जनप्रधनाय परिधय इति परिधये जनप्रधनाय स्वाहा जनप्रधनायेति जनप्रधनाय स्वाहा वट वट स्वयमभिगोर्ताय नमः स्वयमभिगोर्तायेति स्वयम् अभिगोर्ताय नमः ऊर्जे ऊर्जे होत्राणां स्वाहा स्वाहा वट वट स्वयमभिगोर्ताय नमः स्वयमभिगोर्तायेति स्वयम् अभिगोर्ताय नमः पयसे पयसे होत्राणां स्वाहा स्वाहा वट वट स्वयमभिगोर्ताय नमः स्वयमभिगोर्तायेति स्वयम् अभिगोर्ताय नमः प्रजापतये प्रजापतये मनवे प्रजापतय इति प्रजापतये मनवे स्वाहा स्वाहा वट वट स्वयमभिगोर्ताय नमः स्वयमभिगोर्तायेति स्वयम् अभिगोर्ताय नमः ऋतमृतपाः ऋतपाः सुवर्वाट् ऋतपा इत्यतापाः सुवर्वाट् स्वाहा सुवर्वाडिति सुमहावाट् स्वाहा वट वट स्वयमभिगोर्ताय नमः स्वयमभिगोर्तायेति स्वयम् अभिगोर्ताय नमस्तृम्पन्ताम् होत्रा घृतस्य यज्ञपतिमृषयः यज्ञपतिमिति यज्ञपतिम् ऋषय एनसा शृण्वन्ति श्रोणाममृतस्य गोपा पुण्यामस्यामुपशृणोमि वाचम् महीम् देवीम् विष्णुपत्नीमझूर्याम् प्रतीचीमेनागुं हविषाय जामः त्रेधा विष्णुरुगायो विचक्रमे महीम् दिवम् पृथिवीमन्तरिक्षम् तच्छ्रोणैति श्रव इच्छमाना पुण्यग्श्लोकं यजमानाय गृह्णवती कान्ताय कल्याणनिधये श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ॐ